नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् नमो नमः। गतकक्षायाम् अस्माभिः यगन्त प्रत्ययः पठितः। यङ् प्रत्ययान्तं रूपं कृत्वा तत्र बहूनि उदाहरणानि दृष्टानि। तद्विषयकं सूत्रं मया न पाठितमासीत्। अद्य तस्य सूत्रस्य अभ्यासं कृत्वा एकं पुनः नाम धातु इति एकं प्रकरणं वर्तते। तस्य प्रकरणस्य कानिचन रूपाणि तेषाम् अभ्यासः अद्य करिष्यामः। यतन्तप्रत्ययः पठितः आसीत्। तत्र सूत्रमेवम् आसीत्, धातोः एकाचो हलादेः क्रियासमभारे यङ्। कंडीशन्स् अस्माभिः ज्ञातव्यं। प्रथमं वर्तते धातुः कीदृशः स्यात्, हलादिः धातुः स्यात्। नाम धातोः आदिवर्णः स्वरः भवेत्। यथा भू इति धातु वर्तते, भू इत्यत्र भकारः हलादि वर्तते। पुनश्च धातुः कीदृशः भवेत्, एकाच एव भवेत्। नाम अच् इत्यस्य स्वरः इति अर्थः। एकाचः धातु नाम तस्मिन् धातौ एकः एव स्वरः भवेत्। द्वितीयं। तृतीयं, तत्र समाभिहारः समभिहारः भवेत्। नाम किं, क्रियासमभिहारः नाम यत्र क्रिया भृशं भवति, पुनः पुनः भवति, मुहुर्मुहुर्भवति। यदि तादृशः क्रियासमभिहारः वर्तते, नाम तद् यदि निमित्तम् अस्ति, धातोः पुनः पुनः तत्र घटना यदि पुनः पुनः भवति, तस्मिन् अर्थे द्योत्ते सति तत्र यम् प्रत्ययः भवति। प्रक्रिया कथं, प्रक्रिया बृहती वर्तते। भू इति धातु अयं हलादि अपि वर्तते, अयम् एकाच् अपि वर्तते। एकः एव स्वरः तत्र विद्यते, हलादि एकाच् अस्ति। क्रियासमविहारः यदि वर्तते, क्रियासमविहार नाम यदि क्रिया पुनः पुनः भवति चेत् तत्र यङ् प्रत्ययः आनेतव्यः। अस्माभिः एवं कृतम्। अधुना भू इति धातु वर्तते, तस्मात् यङ् प्रत्ययः कृतः अनेन सूत्रेण। धातोः हलादिः क्रियासमविहारे यङ्, अनेन यङ् प्रत्ययः आनीतः। ततः यङ् प्रत्ययस्य ङ् इत्यस्य हलन्त्यम् इत्यनेन इत् संज्ञा भवति। ततः आर्धधातुकं शेषः इत्यादिकं सर्वं सूत्रं यङ् तत्र ङ् इत्यस्य इत् संज्ञा इत्यादिकं किमर्थं कृतं, तस्य एकं यस्य कस्यापि इत् संज्ञा वर्तते तत्र प्रयोजनं वर्तते। either लोप it gets and it has some purpose. By putting that ङ्, by adding that ङ्, it gives the meaning that you have to apply the atmanepadi pratyas along with that. So let's see that what happens. Bhu plus ya. Now then, sarvadhatu kardhadhatu kayoho, this is the one sutra which actually does a gunadesha to bhu dhatu, but prapte sati nkiti gipucha ityanena tasya gunasya निषेधः भवति, गुणादेशः न भवति अधुना। तस्मात् तत्र ङित् वर्तते, ङित्वात् गुणादेशः न भवति चेत् भू प्लस् य इति अवशिष्यते। ततः एकं सूत्रम् आयाति, संयङ्गोः। संयङ्गोः धातोः द्वित्वं करोति। अधुना स्थितिः भविष्यति भू प्लस् य। ततः धातोः यत् द्वित्वं कृतं, द्वित्वस्य पूर्ववर्णः प्रथमवर्णः यः अस्ति तस्य पूर्वोऽभ्यास इत्यनेन अभ्यास संज्ञा भवति। यः अभ्यासवर्णः तस्य रस्वः भवति, रस्वादेशः भवति। अधुना भू इति रस्वः कृतः, भू इति कृतः, ततः भू प्लस् य इति जातं। ततः एकं सूत्रम् आयाति, अभ्यासे चर्च। अभ्यासे चर्च अनेन सूत्रेण तत्र किं भवति, भ इत्यस्य ब भवति, तृतीयवर्णः भवति। फ यदि अस्ति चेत् प भवति, भ यदि अस्ति चेत् ब भवति। द्वितीयवर्णस्य प्रथमः भवति, चतुर्थवर्णस्य तृतीयः भवति। अभ्यासे चर्चा अनेन सूत्रेण।
तथा जातं ततः अग्रिमम् एकं सूत्रम् आयाति गुणो यं युकोः अनेन किं भवति यः अभ्यासस्य गुणः यङि परे सति अथवा यं लुकि परे सति अधुना यं प्रत्ययः अस्माभिः कृतः आसीत् तन्निमित्तीकृत्य अधुना अभ्यासितः यः वर्णः भू यः वर्णः तस्य स्थाने गुणादेशः भवति भू इत्यस्य बो इति अभूत् गो भू य एवं रूपं जातं ततः अस्य बोभूय इति पदस्य अधुना धातु इति संज्ञा भवति सनाद्यन्ता धातवः तेन धातु संज्ञा वर्तमाने लट् तुदादि प्रत्ययः आगच्छन्ति किन्तु ङित्वा तत्र आत्मनेपदं भवति अनुदात्तङ्गित आत्मनेपदम् इत्यनेन आत्मनेपदं वर्तते अधुना तत्र सर्वत्रापि त आतां झ था साथां ध्वम् इड्वजिमहिम् इति प्रत्ययः आयान्ति बोभूय पुनः कर्तरि शप् इत्यनेन अ इति विकरणं बोभूय अ प्लस् त इति स्थितिः अ प्लस यकारोत्तर अकारः प्लस अग्रिमः अकारः तत्र अतो गुणे इत्यनेन पररूपं भवति अवशिष्यते बोभूय त अयम् अकारः ड्राप् भवति पररूपं भवति अत्र लिखामि तथा पररूपं भवति चेत् बोभूय इति करणीयम् बोभूय प्लस् त इति स्थितिः ततः चित आत्मनेपदानां टेरे इत्यनेन सूत्रेण तत्र एकारादेशः भवति बोभूयते इति रूपं भवति कथं भवति तद् ज्ञातम् अधुना साक्षात् भवन्तः एवमेव प्रक्रियाम् आश्रित्य इमानि रूपाणि द्रष्टुं नाम रूपं दृष्ट्वा वाक्यानि तु रचयितुं शक्नुवन्ति आम् वदन्तु I didn't understand how the bhu, it became rasva bhu and then it became ba. I didn't understand that part. The sutra says purvobhyasah. By that sutra, the purva letter gets abhyasa saujna. Okay. Then another sutra comes by that sutra. अभ्यासित वर्णः तस्य रस्व संज्ञा भवति रस्व संज्ञा न भवति रस्वादेशः भवति तेन रस्वः अभूत् अभ्यास संज्ञा जिसकी होती है उसकी रस्व उसको रस्वादेश हो जाता है रस्व इस सूत्र से तो इट गॉट द रस्वादेश देन देयर इज अ वन सूत्र अभ्यासे चर्च अभ्यासितः यः वर्णः नाम यस्य अभ्यास संज्ञा वर्तते तस्य चर्त्वं भवति चर्च भवति नाम किं यः क ख ग ग च च ज ज इति वर्णान् भवन्तः जानन्ति एव तत्र द्वितीयः यः वर्णः भवति तस्य अनेन सूत्रेण प्रथमः वर्णः भवति ख छ ठ थ ख क क च कुचुटुतुकु क च ट त प ख छ ठ त फ इमे ख छ ठ त फ एतेषां क च ट त प इति आदेशः भवति ध ध ध ध भ एतेषां गज ड ड भ एते आदेशाः भवन्ति अत्र भकारः आसीत् भ आसीत् तस्य तृतीयः वर्णः कृतः बु इति कृतः भू इत्यस्य बु इति संजातं बाय अभ्यासे चर्च इत्यनेन प फ ब भ यदि द्वितीयः वर्णः तत्र आसीत् चेत् तस्य प्रथमः भवति यदि चतुर्थः अस्ति चेत् तस्य तृतीयः भवति इत्यनेन भू इत्यस्य बु इति कृतं जातं ततः बो भूयते यदि प्रक्रिया अस्माभिः एषा प्रक्रिया क्रमेण पठनीया वर्तते कदाचित् सुबन्तप्रकरणं ततः तिङन्तप्रकरणं तिङन्तप्रकरणानन्तरम् अयं सर्वः प्रपञ्चः आयाति समयः लप्स्यते चेत् निश्चयेन तदपि क्रमेण पश्यामः अस्तु अधुना केवलानि रूपाणि यदि ज्ञायन्ते तेषाम् उपयोगः यदि ज्ञायते तेषाम् उपयोगः वाक्यरचनायां भवति चेत् तद् बहु वर्तते यगन्तप्रत्ययानाम् अभ्यासः कृतः किमर्थम् उपयुज्यते यदा क्रिया पुनः पुनः भवति वृषं भवति तदा तद् द्योतितुम् अत्र यङन्तप्रत्ययस्य उपयोगः भवति अधुना नामधातवः इति एकं प्रकरणं लघुसिद्धान्तकौमुद्याम् आयाति नाम
अत्र वैशिष्ट्यं किम् इति चेत् एतावता अस्माभिः किं पठितं धातुपाठे ये धातवः सन्ति भ्वादि धातवः अथवा जुहोत्यादि तुदादि वगैरह वगैरह तेषां धातूनां पाणिनिना रचितः यः धातुपाठः तत्र प्रदत्ताः ये धातवः तेषाम् उपयोगं कृत्वा अस्माभिः रूपरचना कृता यथा भवति चोरयति गणयति इत्यादिकम् अधुना नामधातुप्रकरणेन किं क्रियते किमपि नाम स्वीक्रियते नाउन and from that noun we can also make kriyapada. So now basically the kriyapada is made by using some name. So we'll learn that in today's prakarana. अस्मिन् धातु पाठस्थः कोऽपि धातुः न गण्यते अस्मिन् प्रकरणे नाम धातु प्रकरणे धातु पाठ विद्यमानः विद्यमानाः ये धातवः तेषाम् उपयोगः अत्र न अपि च सुबन्त प्रातिपदिकात् धातुरूप निर्मितये प्रक्रिया अत्र विहिता वर्तते नाम किं रामादि ये शब्दाः भवन्ति शब्देभ्यः धातु निर्मीयते हिंदी भाषासु अस्माभिः क्रियते कुत्रचित् यथा अपना अपना मतलब अपना जो भी है रिलेटेड तस्य अपनाना इति क्रियापदम निर्मीयते उन्होंने उनको अपना लिया अपनाया तो अपना ये शब्द से अपनाया ऐसा शब्द बनाया अथवा उसका धिक्कार हो धिक्कारणा मतलब धिक्कार शब्द से धिक्कारना ऐसा शब्द बनाया अपना शब्द से अपनाना आदि शब्द बनाते हैं तथैव संस्कृत भाषायाम अपि एतादृशाः प्रयोगाः दृश्यन्ते यथा शब्दः शब्दायते गरुडः गरुडायते इत्यादिकं सर्वं कर्तुं शक्यते कथं भवति अधुना सूत्रं पठामः सुपः आत्मन्यः क्यच् इति एकं सूत्रं वर्तते इशिकर्मणः एषितु सम्बन्धिनः सुबन्तादिच्छायाम् अर्थे क्यच् प्रत्ययः भवति किं स्मर्तव्यम् इच्छायाम् अर्थे इच्छा इति अर्थः यदि विद्यते तस्मिन् अर्थे सुबन्तात् सुबन्तात् नाम रामादि सुबन्तं वर्तते राम आदि शब्दाः सुबन्ताः इति कथ्यन्ते तेभ्यः शब्देभ्यः सुबन्तेभ्यः क्यच् प्रत्ययः भवति उदाहरणं किम् अधुना पुत्रम् इच्छति इति उदाहरणमस्ति पुत्रम् इच्छति पुत्रम् इति द्वितीयान्तं रूपम् आत्मनः पुत्रम इच्छति अपने लिए पुत्र की इच्छा करता है यदि कोई व्यक्ति है वो अपने को पुत्र होवे मुझे पुत्र होवे ऐसी यदि इच्छा करता है तो उस पुत्र की इच्छा इस अर्थ में पुत्री अपि इति धातु रूपं जन्यते कथं भवति पुत्र इति शब्दः पुत्र इत्यस्मात् शब्दात् द्वितीयान्तं रूपं भवति अम् प्रत्ययः भवति अम् सो पुत्र अम् पुनः क्यच् अनेन सूत्रेण क्यच् इति प्रत्ययः आनीयते क्यच् इत्यस्य केवल यकारः अवशिष्यते लशक्व तद्धिति इत्यनेन ककारस्य संज्ञा चकारस्य संज्ञा बाय हलन्त्यं यकारः अवशिष्यते ततः पुत्र अम् य इत्यस्य सनाद्यन्ता धातवः इत्यनेन धातु संज्ञा भवति ततः सुपो धातु प्रातिपदिकयोः एतयोः अवयवस्य सुपो लुप् भवति नाम किम् अनेन सूत्रेण अम् इत्यादि ये प्रत्यय विभक्ति प्रत्ययाः सन्ति खलु तेषां लोपः भवति अवशिष्यते किम् पुत्र प्लस य इति अवशिष्यते पुत्र प्लस य ततः अकृत् सार्वधातुकयोः इत्यनेन दीर्घं भवति किन्तु तत् प्राप्ते सति अग्रिमम् एकं सूत्रम् आयाति सूत्रमस्ति क्यचि च क्यचि परे सति अवर्णस्य ई आदेशः भवति अधुना पुत्र इति शब्दः आसीत् तत्र पुत्र इति शब्दस्य क्यचि प्रत्यय अयं यकारः क्यचि प्रत्ययः वर्तते सः परे सति यदा निमित्तं भवति तदा पुत्र शब्दे विद्यमानः त्रकार उत्तर अकारः तस्य इकारादेशः भवति तेन पुत्री प्लस य इति रूपं जातम् पुत्रीय प्लस अधुना तत्र तिगन्तादि प्रत्ययाः वर्तमाने आयन्ति ति प्रत्यय आयाति सः प्रत्ययः
विकरणेन सह आयाति। पुत्री य प्लस अ प्लस ति इति स्थितिः। यकारोत्तर अकार प्लस विकरणस्य अकार तत्र अतो गुणे इत्यनेन पररूपं भवति। ततः पुत्रीयति इति रूपं भवति। अधुना प्रश्नः प्रष्टव्यः। I didn't understand how from putra you got that e and it became putri. Okay, again I will say. पुत्र इति शब्दः, इति शब्द नाम प्रातिपदिकम्। प्रातिपदिकात् द्वितीया विभक्तेः अम् इति प्रत्ययः आनीतः। कस्मात्? पुत्रम् इच्छति। इच्छा कस्य वर्तते? पुत्रस्य। कर्म विद्यते। इषि धातोः कर्म वर्तते पुत्र इति कृत्वा द्वितीयान्तं दर्शयितुम् अम् प्रत्ययः अत्र मया स्थापितः। ततः द्वितीयान्तात् पुत्र इत्यस्मात् शब्दात् अनेन सूत्रेण सुप आत्मनः क्यच् इत्यनेन क्यच् इति प्रत्ययः उपस्थापितः। ततः अस्य धातु इत्यादिकं संज्ञे इत्यादिकं कृत्वा सुपो धातु प्रातिपदिकयोः इत्यनेन तस्य अम् प्रत्ययस्य लोपः कृतः। अवशिष्यते किं? पुत्र प्लस य इति अवशिष्टम्। अधुना यः यकारः अत्र दृश्यते सः यकारः नास्ति, किन्तु क्यच् प्रत्ययः वर्तते। क्यच् प्रत्यये परे सति सूत्रमायाति यदि क्यच् प्रत्ययः अग्रे वर्तते चेत् ततः अवर्णस्य इकारादेशः भवति। अधुना पुत्र इत्यत्र अवर्णः अस्ति खलु, अकारः वर्तते। तस्य अकारस्य परे क्यच् प्रत्ययः अस्ति खलु, क्यच् प्रत्ययः अपि अस्ति। क्यच् प्रत्यये परे सति, क्यचि परे सति अवर्णस्य स्थाने ई वर्णः भवति। अकारस्य स्थाने ई वर्णः कृतः पुत्री य, एतावता जातं पुत्रीय। ततः पुनः वर्तमाने तिगंत प्रत्ययः आयान्ति। तिप्तज्झि सिप्तस्थ मिब्वस्म इत्यादिकं क्रमेण। यस्य अपेक्षा वर्तते एकवचनं करणीयं चेत् ति प्रत्ययः पुत्रीय प्लस ति प्रत्यय, ति प्रत्यय एकाकिन विकरणेन सह आयाति। अकारः तत्र विकरणम् इति करणीयं। पुत्रीय अ प्लस ति इति स्थितिः। यकारोत्तरे अकारः प्लस अयं विकरस्य अकारः तस्य पररूपं भवति बाय अतो गुणे भवति पुत्रीय प्लस ति इति अवशिष्यते। पुत्रीयति इति रूपं जायते। पुत्रीयति नाम किं? पुत्रस्य इच्छां करोति। मे पुत्रो मत्पुत्रो भूयात्, मम पुत्रः स्यात् इति इच्छा। एतत् जातम् अपरं। प्रश्नः अस्ति चेत् अनम्यूट् कृत्वा पृच्छन्तु। So is it same like सन्नन्त धातवः जो हमने पहले पढ़ा इच्छार्थ? न तत्र पी पठिष्यति पठिष्यति तत्र तु पुनः पा पठ्यते इत्यत्र पुनः पुनः यं प्रत्यये यदा क्रियते तदा पुनः पुनः पठ्यति इति भवति। सम्बन्ध प्रत्यये किं भवति? पठितुम् इच्छति। तत्र धातोः कर्म विद्यते, पठनम् इति कर्म विद्यते। तत्र क्रियायाः एव इच्छा क्रियते, तत्र क्रियापदं भवति। सः सन्नन्त प्रत्ययः क्रियापदात् भवति। अत्र अयं प्रत्ययः सुबन्तात् भवति, नाम शब्दात् भवति। नाम से होता है। What is the difference between subant and tigant? सुबंत मतलब नाम, tigant मतलब वर्ब। अभी जो हम ये प्रकरण पढ़ रहे हैं, इस प्रकरण में हम शब्दों से इन द सेंस नाम शब्दों से हम क्रियापद की उत्पत्ति कर रहे हैं। राम शब्द रामायते, कृष्ण शब्द कृष्णायते, कृष्ण की तरह आचरण करता है। यदि कोई व्यक्ति कृष्ण की तरह बंसी बजाता है, यदि कोई व्यक्ति कृष्ण की तरह मोर पंख सर के ऊपर धारण करता है, तो हम क्या बोल सकते हैं? सह कृष्णायते, वो कृष्ण की तरह आचरण करता है। सह रामायते, वो राम की तरह आचरण करता है। तो ऐसा बना सकते हैं। But why didn't you say here putra ya putriyate it became, right? But you are saying ramayate krishnayate instead of e. There was no e there. Now there are some other sutras. Now we are going to see.
So all the forms will not be same. For some cases there will be exception. For some cases there will be different विकर्ण धातु. और अभी उसके बारे में अभी करते हैं. इच्छार्थक अलग रूप तैयार होता है और आचरणार्थक कोई अलग रूप तैयार होता है. Now here there would be आचरणार्थक कैच प्रत्यय. अगेन उपमानाद आचारे. उपमानात मतलब यहाँ उपमा और उपमेय इनको थोड़ा समझ लेना पड़ेगा हमें. समझना पड़ेगा. उपमान उपमा इत्यादि ज्ञातव्य. उपमानात कर्मणः सुबन्तात् आचारे अर्थे कैच प्रत्यय भवति. नाम तद्वद् आचरति एवं अर्थः ज्ञातव्यश्चेत् अथवा तत्र आनेतव्यश्चेत् तस्मिन् अर्थे आचार्य अर्थे कैच प्रत्यय भवति. तस्मात् भवति उपमानात् कर्मणः सुबन्तात्. यदि उपमानं तत्र विद्यते, उपमानं सुबन्तं नाम शब्दः तत्र वर्तते यस्य उपमा दीयते, तस्मात् शब्दात् किं क्रियते? कैच प्रत्यय भवति. उदाहरणं किम्? अत्र सरलार्थः एवं प्रदत्तः. उपमान रूप कर्मणः सुबन्तात् आचार्ये अर्थे कैच प्रत्यय भवति. उदाहरणं किम्? सः छात्रं पुत्रीयति. इदं वाक्यं वर्तते. सः छात्रैः सह पुत्रम् इव आचरति. इदं वाक्यम्. अस्य वाक्यस्य नामधातुं प्रयुज्य तत्र रूपं निर्मातव्यमस्ति. सः छात्रैः सह शिष्यैः सह पुत्रम् इव आचरति. पुत्रम् इव अत्र उपमानं किं? पुत्रम् इति कृत्वा तस्मात् पुत्र इत्यस्मात् उपमानात् सुबन्तात् कैच प्रत्ययः क्रियते. तेन किं भवति? पुत्र प्लस कैच इति स्थितिः. गतसूत्रम् अस्माभिः यथा पठितं तथैव. पुत्र इत्यस्मात् शब्दात् कैच प्रत्ययः भवति. कैच प्रत्यय परे सति पुत्री य इति अवशिष्यते. ततः आदि प्रत्ययः पुत्रीयति इति रूपं भवति. तथैव विष्णुयति द्विजम् इति वाक्यम्. अत्र विष्णुम् इव आचरति. विष्णुम् इव आचरति. अत्र किं भवति? विष्णु इत्यत्र अकारः नास्ति इति कृत्वा तत्र ई आदेशः न भवति. किन्तु विष्णु इत्यत्र विद्यमानः उकारस्य दीर्घ आदेशः भवति. विष्णुयति इति रूपं जायते. ओके. शत्रु इति शब्दः शत्रुयति इति रूपं भवति. उदाहरणं किम्? मित्रं सः मित्रं शत्रुमेव आचरति. अपने मित्र के साथ वो कैसा व्यवहार करता है? शत्रु जैसा व्यवहार करता है. मित्रं शत्रुमेव आचरति. अथवा मित्रं स्वयं मित्र शत्रु जैसा आचरण. वो मेरा मित्र है लेकिन वो मित्र जैसा आचरण नहीं कर रहा है. वो मेरे साथ शत्रु जैसा व्यवहार कर रहा है. अविनाशस्य मित्रं अविनाशेन सह शत्रुयति ऐसा रूप बनेगा. तथैव मात्रीयति परस्त्रियं. सह परस्त्रियं परस्त्रियं मातृवत् आचरणं करोति इति अर्थः. नाम परस्त्री के साथ उसका व्यवहार कैसा है? आचरण कैसा है? माता समान. मात्रीयति इति रूपं कर्तुं शक्यते. तथैव मित्रीयति पुत्रम् इत्यपि भवति. मित्र अत्र तु अकारान्त शब्दः. अकारान्तत्वात् तत्र चचि च इत्यनेन सूत्रेण दीर्घ इकारादेशः भवति. रूपं भवति मित्रीयति इति. कृष्णति नटः. नटः कृष्णम् इव आचरति. So I have a question. This form of sentences like Shatruyati Mitram is like they're, you're treating your friend as an enemy. That's what it means. Shatrum eva acharati means even he is a friend, but he is not behaving as a friend. He is doing some another, he is behaving like enemy. So that Shatruyati Mitram
is the same as mitram shatrum iva acharati. That is the same, the meaning. Which one? Both are About? shatruyati mitram, right? And then you said mitram shatrum iva acharati. Same sentence. I am just putting into So that's what it means. this That is shatruyati mitram is that meaning. correct. This is the simple sentence. I am putting into here. This is the nama dhatu. Vishnuyati, putriyati, shatruyati, matriyati, mitri. These are nama dhatavah. Can we say like agraja, like pitruyati agrajam? Kim? Like if I have an elder brother, but elder brother is just like the father. He act with me. Correct. Like he taking care of me just like my father. So if can we use this? Yes, here? Putriyati it will be. Okay. Okay. पुनः आत्मनः पुत्रम् इच्छति पुत्रीयति आत्मनः वाचम् इच्छति वाच्यति आत्मनः गीरम् इच्छति गीर्यति आत्मनः पुरम् इच्छति पूर्यति आत्मनः दिवम् इच्छति. Okay, here I need to English meaning I need to change. आत्मनः दिवं नाम स्वर्गम् इच्छति इति दुर्व्यति. अत्र भेदः दुर्व्यति इति ह्रस्वः भवति चेत् तत्र कांटेक्स्ट द्रष्टव्यः. तत्र बहवः धातवः सन्ति. दुर्व्यति इत्यपि वर्तते. दुर्व्यति टू प्ले, टू शाइन, and here it means duryati means one who desires to get heaven. स्वर्ग दुर्व्यति सह दुर्व्यति सह स्वर्गम इच्छति इति अर्थः. आत्मना स्वर्गम इच्छति. आप खुद के लिए जो स्वर्ग की इच्छा करता है सह दुर्व्यति इति अर्थः कर्तुं शक्यते. एतेषाम् उदाहरणानि बहुवारं दृश्यन्ते. बहुषु ग्रन्थेषु दृश्यन्ते. एकम् उदाहरणमत्र स्थापितम्. गुणैरुत्तमताम् गुणैरुत्तमतां याति मोच्चैरासन संस्थितः प्रासादशिखरस्थोऽपि अर्थः अस्य शक्यते वक्तुं किञ्चित्. मनुष्यः गुणैः उत्तमतां याति. न उच्चैः आसन संस्थितः मनुष्यः गुणैः उत्तमतां याति. The position doesn't matter. Where he is, the name and fame doesn't matter. A person becomes famous or person becomes well respected, honored when he has some gunas, qualities. With qualities he will get gunaihi uttamatam yati. He becomes uttama. He becomes well respected, honored. Natu uccha asana samstitah manushyaha. If he is sitting on some with asanam, that asanam is not going to give him well respect and all. उदाहरणं किं? प्रासादशिखरस्थोऽपि काकः किं गरुडायते. If kaka, a crow, is sitting on the palace, on top of the palace, is that crow going to be become Garuda? No, he will never become Garuda even he sits on the top of the palace, because he doesn't have that qualities of becoming Garuda. Even he sits on that sthanam
is not going to give anything to him. That is the meaning. Another one from Panchatantra. Jiryante jiryatah keshah dantah jiryante jiryatah जीर्यतश्चक्षुषि श्रोत्रे जीर्यतश्चक्षुषि श्रोत्रे तृष्णैका तरुणायते तरुणायते जीर्यतः नाम यः पुरुषः जीर्यमाणः वर्तते क्षीणः क्षयन् वर्तते इति अर्थः वृद्धः वर्धमानः वर्तते तस्य केशः Can you say it in explain it in English, because I don't know what jiryante mean. Jiryatah. decay Decay. Okay. होना, old होना, पुराना होना. So one who is growing old, a person who is growing old, तस्य केशाः जीर्यन्ते. केशाः अपि किं भवन्ति? जीर्णाः भवन्ति. Even केशस् are, even hairs are growing old. दन्ताः जीर्यन्ति. दन्ताः अपि जीर्यन्ति, जीर्णाः भवन्ति. तद्वत् जीर्यतः चक्षुषि श्रोत्रे. One who is growing old, his eyes also get old. और जीर्ण, जीर्ण का और अच्छा शब्द होता है जीर्ण होना, मतलब कमकुवत, उनकी शक्ति नष्ट होना जीर्ण हो, है ना. किंतु पुरुषः वृद्धः भवति तदापि तस्य एका सर्वदा तरुणायते. कहा सा? तृष्णा, इच्छा. तृष्णा तु, तृष्णा तथा इच्छा तत्र भेदः. तृष्णा भिन्ना, पुनश्च इच्छा भिन्ना. इच्छा सात्विकी इच्छा भवितुम् अर्हति. तृष्णा नाम सर्वं प्राप्ते अपि यदि मम सकाशे तन्नास्ति चेत् अहं सुखी नास्मि इति भावना तृष्णा इति उच्यते. Until I get that, I will not be happy. I have to get that. That kind of strong desire is called Trishna. Not good. Trishna eka tarunayate. Only the means one who is growing old, all the parts of body will decay. But this Trishna, the desire, will always stay taruna. I don't know how to translate. Tarunayate मतलब इंग्लिश मीनिंग क्या होगा उसका? अप्रोप्रिएट धातु उसका. Taruna means he is like still young. What did you say, Trupti? No, I said forever 21. Forever? No, I'm just saying forever young. There is a shop name called Forever 21. Yes. No, Taruna Avastha is like between the Balya Avastha and Yauvan Avastha. That that time. Not the young enough, like mature, and not like the child, bacha. Right. Evamev, a similar thought is presented in Bhartrhari's Vairagya Shatakam. I think in the Tarun word come in the Bhaj Govindan Stotra somewhere, right? Taruna Avastha. बालस्तावत् चिन्तासक्तः, तरुणस्तावत् तरुणे सक्तः, वृद्धस्तावत् चिन्तासक्तः, परमो ब्रह्मणि कोऽपि न लग्नः. Like that. Yes. Tarunastāvat taruni saktah. So the Krishna or that desire continues. This is how Acharya says, but nobody desires that supreme Brahma. Similar thought now, जीर्यते जीर्यतः केशः, उसके जैसा. वलिभिर्मुखम् आक्रान्तम् पलिपैः अंकितं शिरः गात्राणि शिथिलायन्ते कृष्णैका तरुणायते. नाम वली नाम क्या बोलते उसको? वली आना. हाँ, चेहरे के ऊपर वली आते हैं. Wrinkles. हाँ, Wrinkles. wrinkle. What is that word?
रिंकल्स बोलते हैं। रिंकल्स, रिंकल्स, चेहरे के ऊपर रिंकल्स आना, बूढ़े दिखना। वलिभिः मुखम आक्रांतम, मुखस्य उपरि नाम मुखम वलिभिः आक्रांतम, the wrinkles has covered the attack, akrantam, or not attack, but the wrinkles are appearing on face. पलितैः अंकितम शिरः, द सिर के ऊपर जो भी केश है, शिरोरुह है, वो सारे अभी सफेद हो गए हैं। पलितैः अंकितम शिरः। अधुना पलितम जातम नाम सफेद, नॉट सफेद बट काइंड ऑफ जटावत उनका कलर होता है ना, वो तांबूस कलर, ना तांबूस, ग्रे ग्रे, उसको वो कुछ अलग होता है। पूरे वाइट भी नहीं होते वो केश, तांबू मतलब थोड़े सोनेरी कलर के। पलितम गात्राणि शिथिलायन्ते, all the gatras, all the parts of body शिथिलायन्ते, they become very slow. But तृष्णैका तरुणायते. Another one. There was one more sutra, I will cover that, and within 2 minutes I will be able to finish that. Kashtaya Pramane, along with the dhatu, the kashtayate is the form is made by kyan pratyaya. Now different pratyaya, kyan pratyaya and nira it vartate iti krutva atmanepadi form kashtayate. Before that we were looking at putriyate parasmaipadam, atra tu आत्मनेपदं निवित्वात्, तत्र तु क्यच् चकारः आसीत् इति कृत्वा तत्र परस्मैपदम्। कष्टाय क्रमते नाम पापं कर्तुम् उत्सहते इति अर्थः। कष्टायते, पाप करने के लिए बड़ा उत्सुक है, उसके लिए कष्टायते ऐसा शब्द बनाते हैं। ततः पुनः एकं सूत्रं वर्तते, शब्द वैर कलहाब्रकन्वमेघेभ्यः करणे एतेभ्यः कर्मभ्यः अर्थेभ्यः करोति इति अर्थे क्यं प्रत्ययः भवति। अधुना शब्दायते, वैरायते, कलहायते, अभ्रायते, कन्वायते, मेघायते इमानि रूपाणि निर्मातुं शक्यन्ते। शब्दायते, शब्दं करोति शब्दायते, वैरं करोति वैरायते, कलहं करोति कलहायते इत्यादिकं ज्ञातव्यम्। एकः नीतिशतकात् एकः श्लोकः अत्र उपस्थापितः। वन्निस्तस्य जलायते जलनिधि कुल्यायते, स्वप्नशिलायते मृगपति सद्यः कुरंगायते, माल्यगुणायते विशरसः पीयूषवर्षायते, दुर्लभतमं शीलं समुन्मीलति इति वर्तते। साधु श्लोकः सर्वम्। इतोपि एकं अस्य अर्थं वयं पश्यामः एव। गात्रं संकुचितं गतिर्विगलिता, भ्रष्टा च दन्तावलिः, दृष्टिर्नश्यति वर्धते बधिरता, वक्रं च लालायते, वाक्यं नाद्रियते च बान्धवजनो, भार्या न शुश्रूषते, हा कष्टं पुरुषस्य जीर्णवयसः, पुत्रोऽप्यमित्रायते। यदा मनुष्यः वृद्धः भवति, वृद्धाप्यकाले पुरुषाणाम् अथवा मनुष्याणां कीदृशी स्थितिः भवति तस्य वर्णनं भर्तृहरिणा अत्र कृतम्।